ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ त्रयोदशोऽध्यायः। क्षेत्रज्ञ विभाग योगः। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते। एतत् यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तत्त्वितः। क्षेत्रं क्षेत्रज्ञञ्चापि मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मतं मम। तत्क्षेत्रयश्च यादृच्छ यद्विकारि यत् स च यत्प्रभावस्य तत्समासेन मे शृणु। बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपतैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। इच्छाद्वेषः सुखं दुःखं सङ्गादश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं धैर्यमात्मविनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरणभिष्वङ्ग पुत्रधार हृदाहिषु नित्यं समचित्तत्वम् इष्टानिष्टोपपत्तिषु। मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् संसदि। अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानै यततोऽन्यथा। ज्ञेयै यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत् परं ब्रह्म तत्सत्तन्नासदुष्यते। सर्वतः पाणिपादं तते सर्वतोक्षिचिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च बहिरन्तस्य भूतानाम् अशरञ्चरमेव च सूक्ष्मत्वात् तदविज्ञेयं दूरस्थं शान्ति के च तत् अविभक्तं च भूतेषु विभक्तमिव संस्थितं भूतभर्तृ च तज्ज्ञेयं रसिष्णु प्रभविष्णु च। ज्योतिषामभितज्ज्योतिः तमसः परमुच्यते। ज्ञानं ज्ञेयं ज्ञानगम्यं श्रुति सर्वस्य विष्टितम् इति। क्षेत्रं तथा ज्ञानं
ज्ञेयं चोक्तं समासतः मद्भक्त एतद् विज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव विद्यनादि उभावपि विहारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरण कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसत् योनिजन्मसु उपद्रानिष्टुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति साप्युक्तः देहेऽस्मिन् पुरुषः पर ययौ वेत्ति पुरुषं ययेवौ वेत्ति पुरुषं प्रकृतिज्ञा प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये संख्येन योगेन कर्मयोगेन चापरे अन्येत्वेव जानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चाति तरन्तेव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमा क्षेत्रक्षेत्रज्ञयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यस्तव विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यथा भूतपृथक् भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म संपद्यते तथा अनादित्वान् निर्गुणत्वान् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत् योगः कृष्णल्लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत क्षेत्रज्ञयोरेवम् अन्तरज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः। गुणत्रयविभागयोगः। श्रीभगवानुवाच परं भूय
प्रवक्ष्यामि ज्ञानानाज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गे नोपजायन्ते प्रलये न व्यतन्ति च मम योनिर्महद् ब्रह्म तस्मिन् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महत् योनिः अहं बीजप्रतः पिताः सत्त्वं रजस्तम इति गुणः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन पद्नाति ज्ञानसङ्गेन चानग रजोरागत्मगौ विद्धि तृष्णासङ्गसमुद्भवम् तन्निपद्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजौ विद्धि मोहनं सर्वदेहिना प्रमादायस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे संजयत्युत रजस्तमश्चापि भूयः सत्त्वं भवति भारत रजस्तस्वन्तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानै यथा तथा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृगाः रजस् एतानि जायन्ते विवृद्धे भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस् एतानि जायन्ते वृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयै याति देहभृत् ततो तमविधा लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलः फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वा संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्तः मध्ये तिष्ठन्ति राजसः जगन्यगुणवृत्तस्ताः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं यथा दृष्टानुपश्यति गुणेभ्यश्च परौ वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानदीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच
कैर्लिङ्गैस्त्रीन् गुणानेतान् अधीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न त्वेष्टि प्रवृत्तानि निवृत्तानि काङ्क्षति न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विशाल्यते गुणवर्तन्त एव यो वत्तिष्ठति निङ्गते समदुःख समदुःखस्वस्थः समलोष्टाश्मकाञ्चनः दुल्यप्रिया प्रियो धीरः दुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः दुल्यो मित्रारिपक्षयोः सर्वारम्भ परित्यागी गुणातीतः स उच्यते। माञ्चयोग्यभिचारेण भक्तियोगेन सेवते सगुणान् समधीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहाम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य कान्तिकस्य च। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। ॐ श्रीपरमात्मने नमः। श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलं मदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तौ वेद स वेदवित् अदर्शोत्पं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अदर्श्यमूलान्यनुसन्दतानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येकः तथोऽभ्यलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सविरूढमूलम् असंज्ञशस्त्रेण दृढेन चित्वा ततः पतन् तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः त्वमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्वाणमोघाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययन्तते न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतैस्थानि कर्षति शारीरै यतवाप्नोति यच्चाप्युक्तः क्रामतीश्वरः
गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत उत्क्रामन्तं स्थितौ वापि भुञ्जानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषाः चक्षुषः यदन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यदन्त्योऽभ्यकृतात्मानः नैनं पश्यन्त्यचेतसः यदा नित्यगतं तेजः जगदः भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् गामाविश्यच्च भूतानि धारयाम्यहमोजसा पुष्णानि शौषति सर्वाः समो भूत्वा रसात्मकः अहौ वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य साहां श्रुतिसन्निविष्टः मत्तः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृत् वेदविवेद चाहं त्वामिमौ पुरुषौ लोके सरक्षाक्षर एव च चरः सर्वाणि भूतानि भूतस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्यः विभवर्त्यो यय ईश्वरः विभवर्त्यव्यय ईश्वरः यस्माक्षरमतीत्योऽहम् अक्षरादभिचोत्तमः अथोऽस्मि लोके वेदेश्च प्रथितः पुरुषोत्तम यो मामेवमसम्मूढः जनाति पुरुषोत्तमं सर्वसर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत् यस्य भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः।